ओम ओम मध्यपूर्वोच्चरिते मंगलविशेषमतिष्ठाडामुन्नतिधौ प्राचीना वीरमानस्कमातुः प्रारसंवत्सरिकमृताहाख्यानश्राद्धे मातृपितामहि प्रपितामह्यः भारद्वारसगोत्राः भगीरथं भागीरथम्म रामम्म वेङ्कटम्मप्परायीनां वसुर्ग्रार्चरूपाणां शाश्वतस्वर्गादि पुण्यलोकबलावाप्त्यर्थं गङ्गाघोरामर्योर्मध्यदेशे तारकया क्षेत्रे भीममण्डले महोदरी समीपे सालग्राम हरिविश्वेश्वर समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ पारकया क्षेत्रे विरमानस्का मातुः स्वर्गादि पुण्यलोकबलावाप्त्यर्थं पारकया क्षेत्रे सविजन देशकोणबाबूपवीति तिलोरकपिण्डप्रदानं करिष्ये प्राचीनावीति पिण्डदानदे श्रीहर्द्रेणानुलुप्य अपामेध्यं यज्ञनकंसदेवकंसवमस्तमे आच्छेत्ताभो मारिषञ्जीवानि शरदशरम् आच्छिनत्ति अपहत असुरार्क्षागुंसपिशाचा वेदशरः वेरमुद्धृत्य शुन्धन्तां जनमानस्क मातरः वसरूपा शुन्धन्ता पितामह्यः रुद्ररूपाः शुन्धन्ता प्रपितामह्यः आर्त्यरूपाः आनन्दपितरो मनोजवसः सकृदाच्छन्नं बर्हिरोरुणामृतस्योनं पितृभ्यस्ताभराम्यहम् अस्मिन् सेदन्तु मे पितरः सौम्याः पितामहः नूलिनोद्रपिट्टनतर्फलमिद प्रपितामहाश्चानकैः सह मार्जयन्ता जनमानस्कमातरः वसरूपाः मार्जयन्ता पितामह्यः रुद्ररूपाः मार्जयन्तां प्रपितामह्यः आर्त्यरूपाः आरन्त